भगवान की जय। चिंतामणि पार्श्वनाथ भगवान की जय। ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य, ओम नमः सिद्धेभ्य। श्री वीतरागाय नमः। ओम नमो अर्धे भगवते श्रीमते पार्थ तीर्थंकराय द्वादश उपवेशाय शुक्ल ध्यानाय पवित्राय सर्गाय स्वयंभुवे सिद्धाय हृदय परमात्मने परम सुखाय त्रिलोके मयि व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोके संग्रहाय सत्य ज्ञानाय सत्य ब्राह्मणे धरणि मंडल मंडल मंडिताय ऋषि हारिका श्रावक श्राविका प्रमुख चतुर्सगो सर्ग विनाशनाय घाती करम विनाशनाय घाती करम विनाशनाय अपवायं छिन छिन विविंदे मृत्युं अतिकामं गतिकामं क्रोधं सर्वोत्सर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वाग्निभयं सर्वशत्रुभयं सर्वचोरभयं सर्वदुष्टभयं सर्वमृगभयं सर्वमश्चक्रं भयं सर्वपरमन्त्रं सर्वशूलरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वक्रूररोगं सर्वनरमारे सर्वगजमारे सर्वासमारे सर्वगोमारे सर्वमहिषमारे सर्वधन्यमारे सर्ववृक्षमारे सर्वगुलमारे सर्वपत्रमारे सर्वपुष्पमारे सर्वफलमारे सर्वराष्ट्रमारे सर्वदेशमारे सर्वविश्वमारे सर्वेताल भयं सर्वेदनीयं सर्वमोहनीयं सर्वकर्माष्टकं छिन छिन विन्दे। ओम सुदर्शन महाराज मम चक्रम विक्रम तेजो बल शौर्य वीर्य शांति कुरु कुरु सर्वजनानंदनम सर्वभ्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेत कपट मटल पतल दौना मुख संभानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्वयजानंदनम सर्वदुःखन हन दय दय पच पच कुट कुट शीघ्रम शीघ्रम यत् सुखं त्रिलोकेषु व्याधिवसन वर्जितम् अभयं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। शिवमस्तु गुणगोत्र धन धान्य सदास्तु। चंद्रप्रभु वासुपूज्य मल्ली वर्धमान सुल्तान शीतलनाथ मुनीश्वर नैवनाथ पार्श्वनाथ तेभ्यो नमः। श्री शांतिरस्तु, शिवमस्तु, जयोस्तु, नित्यमारोग्यमस्तु, सर्वेषां पुष्टिरस्तु, तुष्टिरस्तु, समृद्धिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, कुलगोत्र धनधान्य सदास्तु, श्री सदन बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं हरं नमो संपूर्ण कल्याण मंगल रूप मोक्ष पुरुषार्थ भवतु। ओम नमो हरते भगवते श्रीमते प्रक्षिणा से दोषकलमसाय दिव्य तेज मूर्ते नमः। श्री शांतिनाथाय शांतिकराय सर्वपाप नाशनाय सर्वविघ्न विनाशनाय सब रोगों सब पर सर्व मृत्यु विनाशनाय सब कर्तव्य क्षुद्रोपद्रव विनाशनाय सब छामडामर विनाशनाय। ओम राम ह्रीं रोम अशिवशाय नमः। सब देशस्य चतुर्विसंगस्य तथैव सर्व विश्वस्य तथैव मम शांति धाराकर्तानां श्रेष्ठी श्रीमान गौरव जैन जी सुनपुरा निवासना से श्रेष्ठी श्रीमती रजनी जैन जी मेरू जैन जी सुरनपुरा निवासस्य परिवारस्य श्रेष्ठी श्रीमान रविकांत जैन जी सपरिवारस्य विजय जी सपरिवारस्य मंजू जी सपरिवारस्य सब ज्ञानदानम गुरुकुल के छात्र छात्रा सपरिवारस्य सब संस्थान महिलादानम के कार्यकर्ता सपरिवारस्य गोवर्धन जी के दिल्ली निवास सपरिवारस्य शीघ्र स्वास्थ्य लाभ हेतु मयंक जी के पिताजी के शीघ्र स्वास्थ्य लाभ हेतु पटना निवासना सपरिवारस्य सब शांति कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु वस्वाहा। शांति शिरोधर शासनानां शांति निरंतर तपो भविभावितानां शांति कसाजवति वैभवानां शांति सेवामहिमानि पुङ्गिदानां सम्पूजिकानां प्रतिपालिकानां यतीं दिशामानि तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान जिनेन्द्रं करोतु शांति भगवान।